कृतश्रीरविस्तुति दृष्ट्वैवं देवदेवस्य रूपं भानोर्महात्मनः विस्मयोत्फुल्लनयनास्तुष्टौ स्ते दिवाकरः कृताञ्जलीपुटो भूत्वा ब्रह्मास्तोतुं प्रचक्रमे प्रणम्यशिरसा भानुमिदं वचनमब्रवीत् ब्रह्मोवाच नमस्ते देवदेवेशा सहस्रकिरणोज्ज्वला नमस्तेस्तु नमस्ते, नमस्ते कोणवल्लभा भास्कराय नमो नित्यं कशोल्काय नमो नमः विष्णवेकालचक्राय सोमायामिततेजसे नमस्ते पञ्चकालाय इन्द्राय वसुरेतसे खगाय लोकनाथाय एकचक्ररथाय च जगद्धिताय देवाय शिवायामित तेजसे तमोघ्नाय सुरूपाय तेजसां नमः अर्थाय कामरूपाय धर्मायामित तेजसे मोक्षाय मोक्षरूपाय सूर्याय च नमो नमः क्रोधलोभविहीनाय लोकानां स्थितिहेतवे शुभाय शुभरूपाय शुभदाय शुहात्मने शान्ताय शान्तरूपाय शान्तयोस्मासु वै नमः नमस्ते ब्रह्मरूपाय ब्राह्मणाय नमो नमः ब्रह्मदेवाय ब्रह्मरूपाय ब्रह्मणे परमात्मने ब्रह्मणे च प्रसादं वै गुरुदेव जगत्पते एवं स्तुत्वा रविं ब्रह्मा श्रद्धया परया विभो तोष्णीमासीन्महाभाग प्रहृष्टेनान्तरात्मना ब्रह्मणोऽनन्तरं रुद्रः स्तोत्रं चक्रे विभावसोः त्रिपुरारिर्महातेजः प्रणम्य शिरसारविम् महादेव उवाच जय भावजयाजेया जय हंसदिवाकरा जय शंभो महाबाहो भूदरा, जय लोकप्रदीपेन जय भानो जगत्पते जय कालजयानन्ता संवत्सरशुभानना देवादिते पुत्रा कश्यपानन्दवर्धना तमोघ्नजय सप्तेश जय सप्ताश्ववाहन ग्रहेश जय जय कालेश शङ्कर अर्थकामेश धर्मेश जय मोक्षेश मोक्षेशर्मदा जय वेदाङ्गरूपाय ग्रहरूपाय वैगतः सत्याय सत्यरूपाय सुरूपाय शुभाय च क्रोधलोभविनाशाय कामनाशाय वैजया कल्माशपक्षिरूपाय यतिरूपाय शम्भवे विश्वाय विश्वरूपाय विश्वकर्माय वैजय जयोऽङ्कारवषट्कार स्वाहाकार स्वधाय च जयाश्वमेधरूपाय चाग्निरूपार्यमाय च संसारार्णवपीताय मोक्षद्वारप्रदाय च संसारार्णवमग्नस्य मम जगत्पते हस्तावलम्बनो देव भवत्वं गोपतेऽद्भुता ईशोऽप्येवमहीनाङ्गं स्तुत्वा भानुं प्रयत्नतः विरराजमहाराजा प्रणम्य शिरसारविम् अथ विष्णुर्महातेजः कृताञ्जलिपुटोरविम् उवाच राजशार्दूला भक्त्या श्रद्धा समन्विता विष्णुरुवाच नमामि देवदेवेशं भूतभावनमव्ययम् दिवाकरं रविं भानुं मार्ताण्डं भास्करम्भगम् इन्द्रं इन्द्रम् विष्णुम् हरिम्हंसमर्कम् लोकगुरुं विभुं त्रिनेत्रं त्रक्षरं त्रङ्गम् त्रिमूर्तिं त्रिगतिम् शुभं षण्मुखाय नमो नित्यं त्रिनेत्राय नमो नमः चतुर्विंशतिपादाय नमो द्वादशपाणिने नमस्ते भूतल्पतये लोकानां पतये, लोका पतये नमः देवानाम् पतये नित्यं वर्णानां पतये नमः त्वं ब्रह्मत्वं जगन्नाथो रुद्रस्त्वं च प्रजापतिः त्वं सोमस्त्वं तथादित्यस्त्वा मोङ्कारक एव हि बृहस्पतिर्भुदस्त्वं हि त्वं शुक्रस्त्वं विभावसुः यमस्त्वं वरुणस्त्वं हि नमस्ते कश्यपात्मज त्वया ततमिदं सर्वं जगत्स्तावरजङ्गमं तत्त्वयेव समुत्पन्नं सदेवासुरमानुषम् ब्रह्मा चाहञ्चरुद्रश्च समुत्पन्ना जगत्पते कल्पादौतु पुरा देवास्थितयो नगा। नमस्ते वेदरूपाय अह्नरूपाय वै नमः नमस्ते ज्ञानरूपाय यज्ञाय च नमो नमः प्रसीदास्मासु देवेश भूतेश किरणोज्ज्वला संसारार्णवमज्ञानां प्रसादं कुरु गोपते वेदान्ताय नमो नित्यं नमो यज्ञकलाय च इति श्रीभविष्ये महापुराणे ब्राह्मेपर्वणि त्रिपञ्चाशदुत्तरशततमोऽध्याये त्रिदेवकृतश्रीरविस्तुतिः